शुक उवाच एवं विवसितो बुद्ध्या समधाय मनोहृदि जजापरमं जा जाप्यं प्रागजन्मननुशिक्षितम् श्रीगजेन्द्र उवाच भगवते तस्मै एत एतच्चिदात्मकम् उषा आदिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदम् एनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्ममिदं निजमाय क्वचित् विभातं क्वचित् अतिरोहितम् अविदृक्षाक्षयुभयं तदिक्षते स आत्मूलोऽवत मां परात्परः कालेन पञ्चत्वमितेषु कृष्णशो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गम्भीरम् यस्तस्य पारे विराजते विभु न अस्य देवारिषयपदं जन्तु पुन कोर्हति गन्तुमीरुतुं यथा नटस्याकीर्तिभिर्विचेष्टुरत्यानुक्रमणसमावतु दिदृक्षयो यस्य पदं सुमङ्गलम् विमुक्तसङ्गामुनयः सुसाधवः चरन्तलोकव्रतमव्रणं वने भूतात्मभूता सुहृदय समे गतिः न विद्यते यस्य न जन्मकर्म वा न ना नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः सोमाय अनुकालमृच्छति तस्मै नमः परेशाय ब्राह्मणे नन्तशक्तये रूपाय नम आश्चर्यकर्मणे नम, नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो विदुराय मनसश्चित्सामपि सत्त्वेन प्रतिलभ्याय निष्कर्मयेण विपश्चिता नम कैवल्यनाथाय निर्वाणसुखसंविदे नम शान्ताय धोराय मूढाय गुणधर्मिणे निर्विशेषाय सम्याय नमो ज्ञानधनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषा आत्ममूलाय मूलप्रकीर्तये मुला नमः सर्वे इन्द्रे गुणद्रष्टे सर्वप्रत्ययहेतवे अस्ताक्षाययोक्ताय सदा भाषाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमनाय नमो पवर्गाय परायणाय णि च नचिदुष्मपाय रक्षोभविस्फूर्जितमानशाय निष्कर्म्यभावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मदिप्रपन्ना मुक्ताय करुणाय नमो ललाय सर्वतनुवृत्त मनसि प्रतीता कृतज्ञदृशे भगवते प्रियते नमस्ते आत्मात्मजाप्तग्रीवितजनेषु शक्तैः दुष्प्रापणाय गुरुशं विवर्जिताय मुक्तात्मभिः हृदये परिभाविताया ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामः भजन्तैष्ठां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययम् करोतु दा हृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाचन्ति एव भगवत्प्रपन्नः यत् अद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुन्द्रमग्नः तमक्षरं ब्रह्म परमं परेशम् अव्यक्तमाध्यात्मिकयोगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमादयम् परिपूर्णमीणे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरः नामरूपविभेदेन फलगव्या च कलया कृतः यथा शिशोगणे सवितु निर्यान्ति समयान्त्या सकृता सः यथा यतोऽयं गुणसम्प्रवाहो बुधिर्मनःखानिशरीरशङ्गः स वै न देवासुरमर्त्य त्र्यङ्गा स्त्री न षण्डो न पुमान जन्तुः नायं गुणकर्मण सन्न चासना निषेधशेषो जयता दशेषः जिजिविषे नाहमियामु वा किम् अन्तर्बहिश्चावितये भयो नया इच्छामि कालेन यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वामात्मजं ब्रह्म अस्मि परमं पदं रोगरन्ध्रितकर्माणो यदि योगविभाविते योगिनोऽयं प्रपश्यति योगेशं तम नतोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेगा शक्तित्रयाय अखिलधिगुणाय प्रपन्नपालय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्तमने नायं वेद स्वमात्मानं यच्छकत्याहं धियाहतम्